सर्वेभ्यो नमस्कारः। अस्माकं संस्कृतभाषा संभाषण अध्ययनद्वारा सनातनधर्मस्य वैशिष्ट्यं ज्ञातुं श्रोतुं तत्र आगताः सर्वाः महोदयाः प्रति आह्वानं व्याहरामि। आगच्छन्तु। यथा वयं प्रति सप्ताहे कुर्मः तथैव अद्यापि वन्दे मातरं गायामः। तदनन्तरं वेद अनुज्ञानुसारं वेद श्लोकानां पठनमपि कुर्मः। अस्तु, धन्यवादः। प्रप्रथमं वन्दे मातरम् इति देशभक्तिगीतं गायामि। वन्दे मातरम् वन्दे मातरम् सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरम् वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी पुल्लकुसुमित द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरम् वन्दे मातरम् वन्दे मातरम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीद सादनम्। श्रीमहागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। ॐ श्रीमहासरस्वत्यै नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्ति शान्ति शान्तिः। मातृदेवो भव
पितृदेवो भव आचार्य देवो भव अतिथि देवो भव ओ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओ शांति शांति शांतिः अस्तु धन्यवादः अद्यतन अस्माकं गुरुवर्यः ब्रह्मश्री नरेन्द्र काप्रे वर्यः अत्र अस्माकं समूहे उपस्थिताः अस्ति अहं महोदयं प्रार्थयामि महोदयं चरणस्पर्शं कृत्वा प्रणामानि कृत्वा प्रार्थयामि महोदय कृपया आगच्छन्तु अस्माकं ज्ञानदानं प्रवचनं च आरम्भं करोतु धन्यवादः महोदय आरम्भं कर्तुं शक्नोति महोदय नमस्कारः महोदय आरम्भं करोतु मम शब्दः श्रूयते खलु आं महोदय धर्मदृढस्तब्धमूलः वेदस्कन्धः पुराणशाखाढ्यः क्रतुकुसुमः मोक्षफलः मधुसूदनपादपो जयति महोदय भवन्तं द्रष्टुं न शक्नुमः ओम जानामि आम् यदा अहम् आम् इच्छेयं तदा भवान् अस्तु महोदय द्रक्ष्यति तावत्पर्यन्तं कथं द्रक्ष्यति आम् आम् अस्तु महोदय अत्र तु इदं स्वीक्रियते यावदहं न दर्शयितुमिच्छामि तावत्पर्यन्तं भवन्तः द्रष्टुं न शक्नुवन्ति इति महोदय सत्यं सत्यं अत्र अहं सामान्यः भवान् अपि सामान्यः आं महोदय तर्हि जगत्स्रष्टुः परमेश्वरस्य दर्शनविषये अपि एषः एव न्यायः खलु आम् केवलं बलात्कारेण अहमेव द्रक्ष्यामि इति कथं शक्यते यदा सः एषः भक्तः मां पश्येत् इति संकल्पयति तदा एव वयं शक्ताः भवामः आम् एवं सत्यं स्थितिः अस्ति अतः दर्शयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता इति दशमे अध्याये गीतायां भगवान् उक्तवान् तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजन्तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता इत्यादि अतः सः इच्छेत् एनम् अहं द्रक्ष्यामि तदा एव द्रष्टुं शक्नुवन्ति अस्तु इदानीं प्रायः इदं यन्त्रं कार्यं कुर्यात् इदानीं तु यन्त्राधीनमस्ति तपसः अधीनं भक्त्यधीनं भगवदधीनम् एवं पूर्वं भवति स्म इदानीं सर्वं यन्त्राधीनमस्ति अस्तु
आं महोदय। वेद संस्कृति समिति द्वारा समायोजिते अस्मिन् सदाचार स्वरूपमित्याख्ये चिंतन प्रसंगे क्रमागतस्य भोजन विषयस्य अवशिष्ट अंशानां चिन्तनार्थं वयं सर्वे पुनः अत्र समागताः। गतभानुवासरे नैकान् अंशान् वयं ज्ञातवन्तः। तच्च सूत्रानुरोधेन अस्माभिः सर्वं पठितम्। वेद संस्कृत समितेः कार्यं चिन्तनं लक्ष्यम् एवं भवति यत् सर्वः अपि भारतः भारतीयः प्रत्येकः अपि भारतीयः पुरुषः स्त्री च सर्वे वेदं जानीयुः, संस्कृतिम् आचरेयुः। वेदानां ज्ञानं, संस्कृतेः आचरणम्। इदं द्वयमपि अस्ति संस्कृताधीनम्। संस्कृतं भाषा एतावान् परिचयः सर्वेषाम् अस्ति। किंच यदि सूक्ष्मं चिन्तयामः संस्कृतं बाह्यरूपेण भाषा, किंच संस्कृतस्य आन्तरङ्गिकं स्वरूपं यदि पश्यामः तर्हि तत्र जगतः जगदीश्वरस्य जीवस्य च संपूर्णं विज्ञानं, संपूर्णं सदाचरणं, संपूर्णं मार्गदर्शनं संस्कृतस्य आन्तरङ्गिकं रूपम्। सर्वे संस्कृतं पठेयुः, सर्वे वेदं जानीयुः। वेदस्य ज्ञानम् अन्तिमं सोपानं, संस्कृतेः आचरणं प्रथम सोपानं। संस्कृतेः आचरणं अज्ञानेन, कौटुंबिक संस्कार बलेन, सामान्य समाज प्रवाह दर्शनेन चलति। किंच ज्ञानपूर्वकं सश्रद्धं संयुक्तिकं आचरणं तदा एव संभवति यदा संस्कृत भाषा ज्ञानं, संस्कृत भाषा शिक्षणं, संस्कृतेन संभाषणं
संस्कृतेन पठनं लेखनम् एतत् सर्वं सिद्ध्यति। तदर्थम् एषः प्रयासः वेदसंस्कृतिसमितिः। तत्र अद्य वर्तमानस्य शोभकृत् संवत्सरस्य अन्तिमोऽयम् अवसरः। इतः परं वयं नूतने संवत्सरे पुनः मिलामः। तर्हि अद्य संवत्सरस्य अन्तिमः अवसरः इति कृत्वा अस्मिन् वत्सरे शोभकृत् संवत्सरे मया किं किं संकल्पितं, मया किं किम् आचरितम् अनुष्ठितं, कः संकल्पः पूर्णो जातः, किम् अवशिष्टं, कुत्र लोपाः दोषाः श्रमाः आसन्, तस्य चिन्तनम् अद्य वयं सर्वे कुर्मः। सावकाशं मनसि विचिन्त्य अस्य संवत्सरस्य आरम्भतः मया किं किं चिन्तितं, किं किम् अनुष्ठितम् इति सर्वैः चिन्तनीयम्। द्वितीयः अंशः, इदानीं नूतनस्य वत्सरस्य आरम्भः भविष्यति। तर्हि नूतनवत्सरस्य आरम्भतः अहं किं करवाणि, मया किं कर्तव्यं, किं साधनीयं, किं पठनीयं, किं ज्ञातव्यं, तस्मिन् विषये अपि मिलित्वा सर्वैः सह चिन्तनं भवेत्। तथैव व्यक्तिशः अपि प्रत्येकस्य चिन्तनं यत् पूर्वं जातं तदनुरोधेन अद्य श्वः चिन्तनं समाप्य निर्णयं स्वीकृत्य नूतनवत्सरस्य प्रथमे दिवसे संकल्पः कर्तव्यः नूतनस्य कार्यस्य पठनस्य श्रवणस्य लेखनस्य अभ्यासस्य आरम्भः कर्तव्यः। तदर्थम् एषः उत्तमः अवसरः। अन्ये संकल्पाः यथा समयं, यथा कुटुम्बव्यवस्थां सर्वे कुर्वन्तु नाम, किञ्च अहं नूतने वत्सरे प्रतिनित्यं पञ्चवाक्यानि संस्कृतेन वदामि, प्रतिनित्यं 10 वाक्यानि अहं लिखामि, प्रतिनित्यं नूतनान् शब्दान् अवगच्छामि, प्रतिनित्यं रामायणस्य सर्गद्वयं पठामि, प्रतिनित्यं
भगवद्गीतायाः श्लोकद्वयं पठामि। रामायणस्य प्रतिनित्यं सर्गद्वयपठनेन एकवर्षाभ्यन्तरे सम्पूर्णं रामायणं पठितं भवति, ज्ञातं भवति। तथैव प्रतिनित्यं भगवद्गीतायाः श्लोकद्वयस्य पठनेन संवत्सराभ्यन्तरे एकस्मिन् वर्षे संपूर्णा भगवद्गीता पठिता, ज्ञाता, श्रुता, चिन्तिता, अनुष्ठिता, आचरिता, बोधिता च भवति। गीतायाः पठनं यथा आत्मलाभाय, यथा स्व आनन्दाय, तथैव गीता बोधनं, गीता पाठनं भगवत आनन्दाय। तत्र 18 अध्याये भगवान् वदति, अध्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्याम् इति मे मतिः। मम अर्जुनस्य च यः संवादः अस्ति, भगवद्गीता इति नाम्ना यत् प्रसिद्धमस्ति, तस्य अध्यापनं यः करोति, नाम बोधनम्, अन्यस्य कृते पाठनं यः करोति, सः यः पाठयति, यश्च पठति, तयोः उभयोः नाम शिक्षकस्य विद्यार्थिनां च परस्परं यत् पठनं पाठनं भवति, एषः एव ज्ञानयज्ञः। अनेन ज्ञानयज्ञेन अहम् अत्यन्तं प्रीतो भवामि, ततोपि अधिकं मम प्रियं किमपि नास्ति। अतः भगवत्प्रीति संपादनार्थं वयं सर्वे नूतने वत्सरे संकल्पं कुर्मः, प्रतिनित्यं श्लोकद्वयं भगवद्गीतायाः अहं पठामि, कंठस्थं करोमि, तस्य समयानुसारं व्याख्यानं भाष्यम् अपि अवगच्छामि। तत्र प्रगल्भानि, प्रौढानि, उन्नतानि, उत्तमानि भाष्याणि बहूनि सन्ति। यथा शांकर भाष्यं, रामानुज भाष्यं, मध्वाचार्याणां भाष्यम् एव। सामान्यतः आरंभे येषां न्याय व्याकरण वेदांत मीमांसादि शास्त्र परिचयः उत्तमः नास्ति, तेषां कृते एकं व्याख्यानमस्ति नीलकण्ठीयम्। यः नीलकण्ठः महाभारतस्य व्याख्यानम् अकरोत्, यतो हि भगवद्गीता महाभारतस्यैव भागः इति कारणेन नीलकण्ठस्य भगवद्गीता व्याख्यानम् अस्ति, तत् सुलभं भवति। तथैव श्रीमद्भागवत महापुराणस्य व्याख्याता श्रीधरः इति सर्वे जानन्ति। श्रीधरीय व्याख्यानम् इति प्रसिद्धं भागवत व्याख्यानं।
सः श्रीधरः भगवद्गीतायाः अत्यन्तं मधुरं रमणीयं मनोहरं व्याख्यानं कृतवान्। श्रीधरीयस्य भगवद्गीता व्याख्यानस्य अभ्यासः तथैव मम अनुभवम् अहं वदामि। वयं सर्वे जानीमः विद्यारण्यमहास्वामी इति कश्चन महापुरुषः पंचदशी इत्यादि नैकानां ग्रन्थानां सः रचयिता। तस्य गुरुः विद्यारण्यमहास्वामिनां गुरुः आसीत् कश्चन शङ्करानन्दः। ते अपि जगद्गुरवः शङ्कराचार्याः पीठाधीश्वराः। तेषाम् एकं भगवद्गीता व्याख्यानम् अस्ति। तस्य नाम शङ्करानन्दी इति नाम्ना प्रसिद्धं। शङ्करानन्दी व्याख्यानं। तत् शङ्करानन्दी व्याख्यानम् अपि अत्यन्तं मनोहरं भवति, सुलभं भवति, रमणीयं भवति। एवं अन्यानि अपि बहूनि बहुविधानि व्याख्यानानि सन्ति। एकस्य वा द्वयस्य वा त्रयाणां वा व्याख्यानानां साहाय्येन आधारेण वयं भगवद्गीताभ्यासं प्रयत्नपूर्वकं संकल्पेन साधयामः तर्हि वेदसंस्कृतिसमितेः इदं कार्यं किञ्चित् अग्रे प्रवहति। सर्वे सन्तुष्टाः भवन्ति। तादृशस्य अध्ययनस्य पठनस्य सर्वेषां मनसि दृढः संकल्पः भवतु। यदि सर्वे इच्छन्ति तर्हि सप्ताहे एकवारं क्वचित् आङ्ग्लमाध्यमेन, क्वचित् संस्कृतेन, क्वचित् मातृभाषामाध्यमेन तद्विषयकम् एकीभूय चिन्तनमपि भवितुमर्हति। तेन एकस्य अनुभवः, एकस्य ज्ञानम् अन्येषां कृते अपि सुलभं भवति। अस्तु, मम मनसि संवत्सरान्ते नूतनसंवत्सरस्य प्रारम्भदशायां यच्चिन्तनं तत् किञ्चित् निवेदितम्। नूतनसंवत्सरस्य प्रारम्भात् प्रागेव एषः नूतनः वत्सरः भवतां सर्वेषां सकुटुम्बानाम् अत्यन्तं श्रेयःप्रदः, सुखसौभाग्य आरोग्यकरः, आनन्दवर्धकः भवतु इति भगवन्तं सश्रद्धं प्रार्थ्य प्रकृतम् अनुसरामः। तत्र भोजनस्य सूत्राधारेण सामान्य प्रारंभिकं चिन्तनम् अस्माकं गतसप्ताहे समाप्तं। तत्रैव ये अवशिष्टाः अंशाः तेषां चिन्तनारम्भात् पूर्वम् एकवारं पुनः सूत्रस्य स्मरणं कुर्वन्तः वयम् अग्रे गच्छामः।
अथ भोजन विधि आर्द्रपादपाणि आचान्तः पवित्रपाणि शुचौ देशे प्रत्यङ्मुखः प्राङ्मुखो वा उपविश्य चतुरस्रमण्डले पात्रस्थम् अन्नं प्रणवव्याहृति पूर्वया सावित्र्या अभ्युक्ष्य स्वादोपितो मधोपितो इत्यभिमन्त्र्य सत्यं त्वर्तेन परिषिञ्चामीति दिवा परिषिञ्चेत् कृतं त्वा सत्येन परिषिञ्चामीति रात्रौ अथ दक्षिणतो भुवि भूपतये भुवनपतये भूतानां पतये नम इति नमोऽन्तेन मन्त्रेण प्राक् संस्थं प्रत्यक् संस्थं वा बलीन् विकीर्य समाहितः अमृतोपस्तरणमसीति अपोषणं प्राश्य सव्येन पाणिना पात्रमालभ्य तर्जनी मध्यमांगुष्ठैः प्राणाय मध्यमानामिकांगुष्ठैरपानाय अनामिका कनिष्ठिकांगुष्ठैर्व्यानाय कनिष्ठिका तर्जन्यंगुष्ठैरुदानाय सर्वाभिरंगुलीभिः समानाय च मुखे जुहुयात् सर्वाभिरेव वा सर्वेभ्यो जुहुयात् एवं वाग्यतो भुक्त्वा एतावत्पर्यन्तं गतसप्ताहे अस्माभिः चिन्तितम्। अग्रे वदन्ति अमृतापिधानमसीति अपिधानं प्राश्य शोधितमुखपादपाणिः द्विराचामेत् एवं भुञ्जानः अग्निहोत्रफलमश्नुते बलवृद्धिमान् भवति सर्वमायुरेति इति। अस्तु, अस्य सूत्रस्य स्मरणेन संक्षेपतः सर्वोऽपि विषयः अस्माभिः चिन्तितः। इदानीं कांश्चन अंशान् अग्रे पश्यामः। तत्र बहूनां प्रश्नः भवति, अपोषणम् इति यदस्ति भोजनस्य आरम्भे पुनः भोजनान्ते, अपिधानमसि इति अन्ते, उपस्तरणमसि इति आरम्भे अमृतपदप्रयोगेण मन्त्र सिद्ध्यति। अमृतोपस्तरणमसि अमृतापिधानमसि। तत् कुत्र कुत्र भवेत्, कुत्र न भवेत्, तर्हि तदर्थं वदन्ति यद्यपि सामान्यतया अद्यते इति व्युत्पत्त्या यद्यत् भुज्यते तत्सर्वम् अन्नपदवाच्यम् एव। तत् फलं वा भवतु, मूलं वा भवतु, पयः वा भवतु, जलं वा भवतु, वायुर्वा भवतु, सर्वम् अन्नमेव। तथापि यत्र भक्तस्य खादनं भवति, भोजनं भवति, तदा एव अपोषणम् आवश्यकं, न तु अन्यत्र। भक्तं नाम पक्वतण्डुलाः। याज्ञिकपरिभाषायां चरुः इति वदन्ति। उद्ब्रुवते इति व्युत्पत्त्या ओदनम् इति वदन्ति।
तण्डुलाः विभक्ताः भवन्ति तेषां पाकेन ते भक्ताः भवन्ति नाम एकीभूय तिष्ठन्ति तेन भक्तम् इति वदन्ति यथा ईश्वरस्य भक्तः नाम ईश्वरेण सह लग्नः संलग्नः तथा अत्र भक्तः नाम सर्वेपि तण्डुलाः परस्परम् अत्यन्तं संलग्नाः भवन्ति अतः भक्त इति पदं प्रसिद्धमस्ति भक्त इति पदमेव भाषायां भात् इति जातम् तत्र वाङ्गीभात् इति पदं प्रायः सर्वे जानन्ति उत्तरस्यां दिशि बहुत्र वयं भात् इति पदं शृणुमः तेषां व्यवहारः भात् इति पदेनैव भवति अस्तु अत्र शास्त्रीया परिभाषा का तर्हि तत्र एकं वाक्यम् अत्र दर्शयन्ति सस्यं क्षेत्रगतं प्राहुः सतुषं धान्यमच्युते आमं वितुषमित्युक्तं स्विन्नम् अन्नम् उदाहृतम् यावत्पर्यन्तं क्षेत्रे भवति तावत्पर्यन्तं तस्य सस्यम् इति संज्ञा भवति सस्य श्यामलां वन्दे मातरं मध्ये वयं वदामः अस्माकं भारतमाता सस्य श्यामला अस्ति नाम बहुविधैः सस्यैः श्यामलवर्णा अत्र श्यामपदं हरित दृढहरितवर्णस्य पर्यायपदम् तन्नाम सस्यं नाम क्षेत्रे भूमौ तेलुगु भाषायां व्यवसाय भूमौ यद्भवति तत् सस्यपदवाच्यं तदनन्तरं तृणं पृथक्कृत्य यदा तुषैः सह भवति तदा तस्य धान्यम् इति संज्ञा नाम यस्य बीजधर्मः अस्ति बीजरूपेण यस्य उपयोगः भवति तद्धान्यम् तदेव भाषायां वड्लु इति वदामः वड्लु इत्युक्तौ धान्यम् तदनन्तरम् आमं वितुषमित्युक्तम् यदा उपरि विद्यमान तुषा निराकरणं पृथक्करणं तुषानां पार्थक्यं अन्तः विद्यमानस्य धान्यस्य पार्थक्यं यदा भवति तदा उपरि विद्यमानं तुषं भवति अन्तः विद्यमानस्य आमम् इति संज्ञा भवति कदाचित् यत्र अन्नस्य ग्रहणम् अथवा अन्नस्य उपलब्धिः न भवति तत्र आमम् अस्ति चेत् पर्याप्तं पाकं वयं स्वयं स्वीकुर्मः आमं भवति चेत् अलम् आमदानम् आमश्राद्धम् इति कर्मकाण्डे प्रसिद्धमपि अस्ति तर्हि तुषारहितं यद्भवति तन्नाम आमम् यत् स्विन्नं भवति स्विन्नम् इति पदम् अत्र प्रयुक्तं पश्यन्तु स्विन्नं नाम जलाग्निसंयोगेन पात्रे संस्थाप्य सम्यक्तया आमस्य संस्कारः भवति तेन तत् आम अत्यन्तं मृदु भवति
काठिन्यं नश्यति, तत्र भक्तता आगच्छति, तत्र रुचिः वर्धते, तत्पचनाय सुलभं भवति, तन्नाम अन्नम्। एवं प्रकारेण चतस्रः दशाः क्षेत्रगतं सस्यं, तुषासहितं धान्यं, तुषारहितम् आमम्, उत्तमरीत्या पक्तम् अन्नमिति। तस्मात् पक्वम् इति पदमपि प्रसिद्धमस्ति वेदे। विशेष्य बौधायनाचार्याः पक्वाज्जुहोति, पक्वेन होमः कर्तव्यः इति बहुत्र वदन्ति। भोजनस्य आदौ ये मन्त्राः पठ्यन्ते तेषु ओदनमुद्ब्रुवते परमेष्ठी वा एषः यदोदनः परमामेवैनग्श्रियं गमयति इति एकः मन्त्रः, याजुषमन्त्रः प्रसिद्धः। तत्र ओदनशब्दस्य प्रयोगः अस्ति। वैदिकः एषः शब्दः। कुतः ओदनपदम् अत्र आगतं तर्हि उद्ब्रुवते, यदा तण्डुलाः अथवा आम जले पात्रे वयं स्थापयामः, अधः अग्निसम्पर्कः भवति, तदानीम् अग्निसंयोगेन अत्यन्तः तापः भवति, अतितापेन तप्तं तत्सर्वम् उद्ब्रुवते, नाम शब्दं करोति, उपरि उपरि शब्दं करोति। उपरि उपरि शब्दं करोति इति व्युत्पत्त्या ओदनम् इति पदं तत्र सिद्धं भवति। एवं प्रकारेण वसिष्ठस्य वचनमस्ति तिथितत्त्वनामके ग्रन्थे। तत्र निर्णयं वदन्ति, अपोषणम् इति यत् आदौ आवश्यकमस्ति, अमृतोपस्तरणमसि इति, अन्ते अमृतापिधानमसि इति, तत् केवलं श्विन्नस्य भोजनावसरे, नाम केवलम् अन्नस्य सेवनसमये एव एषः धर्मः भवति। यदि इड्ली दोसा इत्यादि अन्यपदार्थानां सेवनं भवति तदानीं तत् अनावश्यकम्। एवम् अत्र कश्चन निर्णयः। न च एवं गुडादौ अपि तदापत्तिः। गुडः अपि एवमेव सिद्धो भवति, किञ्च तत्र एषः नियमः नास्ति। अन्नेन व्यञ्जनम् इत्यादिषु व्रीहादिविकारे एव अन्नपदप्रयोगः। गुडादिपदार्थाः रसाः, अतः तत्र आपोषणम् अनावश्यकं, किञ्च अन्ने वा व्रीहादीनां ये विकारभूताः अन्ये पदार्थाः वा तेषां सेवनसमये आवश्यकम् इति एकः विचारः। एवमेव चित्राहुतिप्राणाहुत्योरपि निर्णयः। तत्रापि अन्नपदप्रयोगात् गृहीतमौनत्यागे अपोषण अकरणे च प्रायश्चित्तमाह संवर्तः। इदानीं कश्चन अन्यम् अंशं पश्यामः। तत्र भोजनसमये मौनम् आवश्यकम् इति कश्चन सामान्यः नियमः। विशेष्य आरम्भे यावत्पर्यन्तं प्राणाहुतिहोमः न भवति तावत्पर्यन्तं तु अवश्यमेव मौनेन भवितव्यं,
तस्मिन् समये सम्भाषणं न कर्तव्यम्, वाङ् नियमः एव कर्तव्यः। एवञ्च आरम्भे अन्ते च अपोषणम् अपि अवश्यं कर्तव्यम्। यदि एतद्वयं न भवति, नाम यदि भाषणं भवति अपोषणं न करोति, तर्हि यो दोषः तस्य दोषस्य निराकरणं कथं? तदर्थं संवर्तस्य ऋषेः वचनमस्ति, अपोषणम् अकृत्वा तु भुङ्क्ते यः अनापदि द्विजः भुञ्जानस्तु यदा ब्रूयात् गायत्र्या 800 जपेत्। सामान्य समये यदि कश्चन भोजन समये भाषणं करोति अथवा अपोषणम् अकृत्वा एव भुनक्ति, तर्हि तस्य दोषस्य निवारणार्थम् 800 गायत्री जपः कर्तव्यः। भोजनानन्तरं सायं संध्या समये वा सायं संध्या वन्दनांग गायत्री जपात् भिन्नः प्रायश्चित्तरूपः एषः 800 गायत्री जपः कर्तव्यः। एषः कश्चन विशेषः अत्र महर्षेः संवर्तस्य स्मृतिग्रन्थात् लभ्यते। अनन्तरं मनुस्मृतेः एकं वचनमस्ति पात्रधारणविषये। भोजनसमये सव्यहस्तेन नाम वामहस्तेन पात्रस्पर्शः अपि कर्तव्यः। तत्र वचनमेवमस्ति, धारयेत् सव्यहस्तेन पात्रं तद्वाग्यतो द्विजः अमृतोपस्तरणमसीत्यपोषानक्रियां चरेत्। वाङ्नियमनं कृत्वा अवश्यं पात्र स्पर्शपूर्वकमेव भोजनं कर्तव्यम्। अपोषण प्रभृति नाम पूर्वापोषणम् उत्तरापोषणं। भोजनात् भोजनस्य आदौ यद्भवति अमृतोपस्तरणमसि तस्य पूर्वापोषणम् इति नाम, भोजनान्ते यद् अपोषणं क्रियते तस्य अमृतापिधानमसि इति मन्त्रेण उत्तरापोषणम् इति संज्ञा भवति। द्वयोः अपोषणयोर्मध्ये वामहस्तेन पात्रस्पर्शः अवश्यं कर्तव्यः। अत्र पात्रस्पर्शविषये केचन इतोपि सूक्ष्माः विशेषाः अग्रे स्मृतिचिन्तामणिः इति कश्चन ग्रन्थः, तस्मात् ग्रन्थात् अस्माभिः द्रष्टव्यः। वचनमेवमस्ति, अंगुष्ठानामिका चैव मध्यमा च तृतीयका तिस्रः द्वे वा अंगुली च प्रशस्ताः पात्रधारणे। अंगुष्ठः अनामिका मध्यमा एवं तिसृभिः अंगुलीभिः पात्रस्पर्शः कर्तव्यः, अथवा द्वाभ्याम् अथवा एकया। पात्रधारणे एवं अंगुलिस्पर्शः आवश्यकः। केचन केवलम् अनामिकया स्पृशन्ति पात्रम्, एवं रीत्या। केचन अंगुलीद्वयेन पात्रं स्पृशन्ति, केचन एवं तिसृभिः अंगुलीभिः पात्रं स्पृशन्ति। तत्र बृहन्नारदीये एकं वचनमस्ति, यावद्विजः अन्नमश्नीयात् पात्रं नैव परित्यजेत्। यावत्पर्यन्तं भोजनं भवति नाम भक्षणं भवति तावत्पर्यन्तं पात्रस्य त्यागः नैव कर्तव्यः।
पात्रस्पर्शपूर्वकमेव भोजनं भवेत्। वामहस्तेन पात्रस्पर्शः अवश्यं भवेत् इति बृहदा नारदस्य वचनम्। अस्मिन् विषये महर्षेः आपस्तम्भस्य विकल्परूपेण वाक्यं दृश्यते, आदेशः दृश्यते। महर्षि आपस्तम्भः किं लिखति धर्मसूत्रेषु? नापजिहीत अपजिहीत वा इति। अंगुलीभिः पात्रस्पर्शः कर्तव्यः न कर्तव्यो वा इति विकल्परूपेण द्वयमपि वदति। अपजिहीत त्यजेत् इति तात्पर्यं नापजिहीत। अतः एतेषां सर्वेषां वाक्यानां साकल्येन विचारे कृते सति विकल्पः इति दृश्यते। पात्रधारणं कर्तव्यम् अथवा पात्रधारणं न कर्तव्यम्। तत्र विशेषं वदन्ति पुनः मदनरत्ने, अयं पात्रधारणनियमः प्राणहोमानन्तरं प्राणहोमपर्यन्तं तु पात्रधारणम् अनिवार्यमेव नित्यमेव। प्राणाहुत्युत्तरं पात्रं धृत्वा भोजनमध्ये न मुञ्चेत् अन्यथा मुञ्चेत् इति कल्पतरुः। कल्पतरुः इति नामके ग्रन्थे एवं प्रकारेण अस्ति। तथैव षट्त्रिंशन्मतम् इति कश्चन ग्रन्थः, तत्र एवम् अस्ति। समुत्थितस्तु यो भुङ्क्ते भुक्तभाजने एवं वैवस्वतः प्राह भुक्त्वा सान्तपनं चरेत्। भोजनार्थम् उपविष्टः, भोजनम् असमाप्य मध्ये उत्तिष्ठति, किञ्चित् कार्यं वा इतस्ततः किमपि करोति, पुनः उपविश्य भुनक्ति। अथवा प्रातः काले भोजनं कृतम् एकस्मिन् पात्रे, पुनः तस्मिन्नेव पात्रे पात्र शुद्धिम् अकृत्वा पुनः भुनक्ति। एवं प्रकारेण यदि कश्चन करोति तर्हि सः दोषः, नाम तथा न कर्तव्यम्। एकदा भोजनार्थम् उपविष्टे सति उत्तरापोषणपर्यन्तं मध्ये आसनत्यागः न कर्तव्यः। अनेनैव स्थित्वा ये खादन्ति तदपि निषिद्धमिति स्पष्टं भवति। उपविश्य एव भोजनं, न तु स्थित्वा। तिष्ठन् भोजनं निषिद्धम्। यदि कश्चन एवं प्रकारेण करोति तर्हि भुक्तभाजने इत्यनेन स्वस्य वा भवतु अन्यस्य वा भवतु, अन्यः कश्चन एकस्मिन् पात्रे भोजनं कृतवान्, इदानीम् अहं तस्मिन्नेव पात्रे पुनः भोजनं करोमि, एवमपि सर्वथा निषिद्धम्। एवं यः करोति तस्य कृते सान्तपनं प्रायश्चित्तं विहितमस्ति। तस्य दोषस्य निवारणं सान्तपन कृच्छ्र प्रायश्चित्त आचरणेन एव सिद्ध्यति। अतः भोजन समये मध्ये उत्थाय पुनर्भोजनं न कर्तव्यं। ततश्च पूर्वभुक्त पात्रे पात्र संस्कारं पात्रशुद्धिम् अकृत्वा पुनर्भोजनं न कर्तव्यम्। अस्तु। महर्षिः अत्रि अस्मिन् विषये एकं धर्मं बोधितवान्। तस्य वचनम् एवमस्ति,
अपोशानं वामभागे सुरापानसमं भवेत् दक्षभागे तु यः कुर्यात् सोमपानसमं भवेत् पुनरापूर्यापोषानं सुरापानसमं भवेत् जलप्राशनम् अपोषणं जलस्य पानं तदर्थं यत् पात्रमस्ति यस्मिन् पात्रे जलं भवति तज्जलपात्रं भोजनपात्रस्य दक्षिणभागे भवेत् न तु वामभागे। वामभागे यदि जलपात्रं स्थाप्यते तेन यदि जलं पीयते वामतः स्थितपात्रस्य वामहस्तेन यदि पानं क्रियते तर्हि तत्पानं सुरापानसमं भवेत्। अतः तन्न कर्तव्यम् अपि तु दक्षिणे भागे पात्रं भवेत् ततः दक्षिणहस्तेनैव जलप्राशनं कर्तव्यं तच्च सोमपान समानं भवति। तथैव पुनरापूर्यापोषानं सकृत्पात्रे यज्जलं स्वीकृतं ततः किञ्चित् पीत्वा किञ्चित् शेषं स्थापयित्वा पुनः अन्यजलं पूरयित्वा पुनः पानमपि निषिद्धमस्ति। नाम यावत् पात्रे अस्ति तावत् जलं सकृत् संपूर्णं पातव्यम्। किंचित् पीत्वा पात्रं संस्थाप्य किंचित् कालानन्तरं पुनः पीत्वा पुनः पात्रं संस्थाप्य तस्मिन्नेव जले अन्यजलस्य पूरणम् इत्यादि सर्वं निषिद्धमस्ति। एषः विशेषः नित्यभोजने अनावश्यकः केवलं श्राद्धभोजनविषये एषः नियमः इति केषाञ्चन अभिप्रायः। अस्तु, अग्रे मार्कण्डेयस्य अन्यदेकं वचनं दर्शयन्ति। महर्षिः मार्कण्डेयः किं वदति? अपोषानं सर्वतीर्थं यावदन्नं न लङ्घयेत् बाहुना लङ्घितं तु अन्नम् अभोज्यं मनुरब्रवीत्। अपोषानं प्राशनार्थं यज्जलं स्वीकृतं यच्च अन्यत्र सर्वं तीर्थमस्ति नाम जलं तस्य उल्लङ्घनं कदापि न कर्तव्यम्। यदि तस्य उल्लङ्घनं भवति लङ्घनं भवति तर्हि तत् त्याज्यमेव, तत् अभोज्यं भवति, तद् भक्षणयोग्यं न भवति। एवमेव अन्यं विषयं वदन्ति ब्रह्मपुराणे अस्ति। तत्र किम् अस्ति? अन्नं ब्रह्मरसः विष्णुः भोक्ता देवः महेश्वर। अन्नं ब्रह्म रसः विष्णुः भोक्ता देवः महेश्वरः एवं ध्यात्वा यः भुङ्क्ते अन्नदोषैर्न लिप्यते। ये अन्नपदार्थाः ते सर्वे ब्रह्ममयाः, ये रसाः ते सर्वे विष्णुस्वरूपाः। अन्नस्य रसस्य च यः भोक्ता सः स्वयं आत्मानं महेश्वरम् इति चिन्तयेत्। एवं ध्यायन् यः भोजनं करोति तस्य अन्नदोषः न भवति। एवं प्रकारेण अनेके सूक्ष्माः विशेषाः तत्र तत्र प्रतिपादिताः सन्ति। महाभारतस्य एकं वचनं यथा रसं न जानाति जिह्वा प्राणाहुतौ नृप
तथा समाहितः कुर्यात् प्राणाहुति मतन्द्रितः मधुराम्ललवणकटुकषाय तिक्तैति ये षड्रसाः प्राणाहुति होम समये तेषां षड्रसानां ज्ञानं न भवेत्। रसना नाम जिह्वा नाम रसनेन्द्रियं तत्र रसग्रहणं न कुर्यात्। केवलं प्राणपोषणार्थम् इदम् अन्नं ब्रह्म रूपं भुज्यमानमस्ति इति धीः तत्र कर्तव्या। एवम् अत्यन्तं जागरूकतया प्राणाहुतिहोमः कर्तव्यः इति महाभारते। बृहत्पराशरस्य कानिचन स्पष्टानि वचनानि येषां स्मरणं सुलभं भवितुमर्हति। तर्जनी मध्यमाङ्गुष्ठलग्ना प्राणाहुतिर्भवेत्। मध्यमानामिकाङ्गुष्ठैः अपानायाहुति स्मृतः। कनिष्ठिकानामिकाङ्गुष्ठैर्व्यानाय परिकीर्तिता। तर्जनीन्दु बहिः कृत्वा उदाने जुहुयाद्धविः। समाने सर्वहस्तेन समुदायाहुतिर्भवेत्। एवं श्लोकाः प्राणाहुति समये प्राणाय स्वाहा इत्यत्र तर्जने मध्यमा अंगुष्ठलग्ना भवेत्। अपानाय इत्यत्र मध्यमा अनामिका अंगुष्ठ तर्जने मध्यमा अंगुष्ठलग्ना प्राणाहुतिः। प्राणाय स्वाहा इत्यत्र एवं भवेत्। मध्यमा अनामिकांगुष्ठैः अपानाय एवं भवेत्। कनिष्ठा अनामिकांगुष्ठैः व्यानाय। तर्जनेन्दु बहिः कृत्वा उदानाय। समाने सर्वहस्तेन। एवं प्रकारेण तत्र विशेषः अस्ति। कनिष्ठिका तर्जनेभ्यां वै उदाने जुहुयात् बुधः इति वचनान्तरम् अन्यस्यां स्मृतौ तथा अस्ति। अस्तु, एवं प्रकारेण अनेके विशेषाः अत्र कथिताः सन्ति। तत्रैव धर्मप्रदीपग्रन्थे प्राणाहुति हवन संदर्भे एकं वचनम् अस्ति। घृतहीनं तु यो भुङ्क्ते नरस्त्वाहुति पंचकं पश्चाद्घृतेन यो भुङ्क्ते द्विजश्चान्द्रायणं चरेत्। यदि भोजनारंभे प्राणाहुति होम समये घृतं न स्वीकरोति घृतहीनः प्राणहोमः भवति। अनन्तरं तत्र घृतं मेलयित्वा भोजनं करोति तर्हि सः महान् दोषः भवति। अन्ने घृतस्य परिवेषणम् आदौ एव कर्तव्यम्। घृतयुक्तेन अन्नेन एव बलिदानं घृतयुक्तेन अन्नेन एव प्राणाहुतिहोमः कर्तव्यः। यदि आदौ घृतम् अस्वीकृत्य होमः भवति अनन्तरं भोजनार्थं घृतं स्वीक्रियते तर्हि सः दोषः भवति। तस्य दोषस्य निवारणार्थं चान्द्रायण प्रायश्चित्तम् आवश्यकम्। अस्मिन्नेव संदर्भे महर्षेः आश्वलायनस्य एकं वचनं प्रयोगपारिजातग्रन्थे नाज्याभिघारणात् अन्नं प्राक् स्पृशेत् मतिमान् नरः। बुद्धिमान् मनुष्यः यावत् पर्यन्तम् अन्ने अभिघारः नाम घृतस्य परिवेषणं मेलनं न भवति तावत् पर्यन्तम् अन्नस्य स्पर्शः अपि न कुर्यात्। तावत् पर्यन्तम् अन्नस्पर्शेनापि दोषः भवति। एवमेव कमलाकरस्य आह्निकग्रन्थे केचन विशेषाः
यदि कदाचित् कस्यचित् गृहे भोजनसमये घृतं नास्ति अथवा विद्यमानं घृतं नष्टं केनापि कारणेन तर्हि किं कर्तव्यं? तर्हि वदन्ति घृताभावे तु संस्कार्यं दध्नाथ पयसापि वा प्राणाहुतिम् अहुत्वा तु यश्चान्नं परिमर्दयेत् तदन्न भोजने तस्य प्राजापत्यं विशुद्धये। यदि घृतं नास्ति चिन्ता मास्तु, तर्हि दधि वा तत्र मेलयतु अन्न संस्कारार्थं। दधि अपि नास्ति, दुग्धं वा मेलयतु। किंच यथा कथंचित् गव्येन नाम गोपदार्थेन अन्नस्य संस्कारः आवश्यकः, तदनन्तरमेव प्राणाहुतिहोमः, तदनन्तरम् एव भोजनम्। एवं यदि कश्चन न करोति तर्हि तस्य शुद्ध्यर्थं पुनः कृच्छ्रप्रायश्चित्तं कर्तव्यं भवति। एवं प्रकारेण अनेके सूक्ष्मविशेषाः अत्र प्रतिपादिताः। इतोपि एकं विशेषम् उक्त्वा अद्यतनं समापयामि। व्यासस्य वचनमस्ति, स्नास्यतो वरुणशक्तिं युह्वतोऽग्निश्रियं हरेत् भुञ्जतो मृत्युरायुष्यं तस्मान्मौनं त्रिषु स्मृतम्। त्रिषु कार्येषु मौनम् आवश्यकम्। तत्र प्रथमं स्नानं, द्वितीयम् अनुष्ठानं, तृतीयं भोजनं। स्नानसमये यदि भाषणं करोति तर्हि जलदेवता वरुणः तस्य शक्तिं हरति, अन्यत्र कान्तिं हरति इति अपि वचनम् अस्माकं स्मरणे अस्ति। अत्र स्नास्यतो वरुणः शक्तिम् इति अस्ति, अन्यत्र स्नास्यतो वरुणः कान्तिम् इति अस्माभिः स्मृतमस्ति। अस्तु, अनुष्ठानसमये सर्वत्र वाग्यतः इति आदौ एव आदेशः भवति। नाम वाङ् नियमनं कृत्वा एव जपस्य वा पूजनस्य वा अर्चनस्य वा होमस्य वा आरम्भः कर्तव्यः। तत्र यदि मौनं न भवति तर्हि यस्य पूजनं क्रियते सः श्रियं हरति। भोजने यदि मौनं न भवति, भाषणं करोति, तर्हि मृत्युः आयुष्यं हरति। अतः भोजनसमये, स्नानसमये तथैव अनुष्ठानसमये मौनेन भवितव्यम्। अत्र महर्षेः अत्रेः वचनं, मौनव्रतं महाकष्टं हुङ्कारेण विनश्यति। मौनमिति अङ्गीकृतं, किञ्च मुखोद्घाटनम् अकृत्वा एवं क्रियते चेदपि मौनं नश्यति। तस्मात् मौनव्रतं महाकष्टं। मौनं केवलं वाङ्मौनं न, मनसि अपि मूकता भवेत्। अस्तु, इतोपि ये विशेषाः, तान् विशेषान् वयं पुनः अग्रिमे भानुवासरे ततश्च क्रमशः पश्यामः। एतावदुक्त्वा अद्यतनं मम व्याख्यानम् अहं समापयामि। पुनः एकवारं सर्वेभ्यः धन्यवादाः, प्रणामाः। ततश्च नूतनस्य संवत्सरस्य प्राक् संध्यायाम् अभिनन्दनानि। ओम तत्सत्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् अಲ್ಲ ಲೈಟ್ ಸಿಕ್ಕಿಂಗ್ ಸರ್ यत् सकलं परस्मै नारायणायेति समर्पयामि। ओम तत्सत्। जयतु भारतं, जयतु संस्कृतम्। ಧನ್ಯವಾದः।
प्रणमामि महोदय। अस्तु। प्रभाकर राव महोदयः। हरि ओम्। नमस्कारः। महोदय वक्तुमिच्छन्ति वा? महोदय, गुरुजी नमस्ते। एकः सन्देहः अस्ति। वदतु वदतु। भवान् एकसूत्रं वक्तवान्, दक्षिणहस्ते एव जलपात्रं स्थापयतु। ओम ओम ओम। अन्यसूत्रे भवान् उक्तवान् भोजनसमये जलपात्रं स्पृश्य एव भोजनं करोतु। जलपात्रं नहीं, भोजनपात्रं स्पृष्ट्वा। भोजनपात्रं भोजनपात्रस्य वामहस्तेन स्पर्शः। जलपात्रस्य प्रथमस्तरे कंटिन्यूअस महोदय, जलपात्रे नीलू ग्लास भोजन समये by keeping it and नीलू तागे ग्लास। करणीय। हाँ, भोजन समये एव भोजनपात्र स्पृशं कर्तुम् आवश्यकम्। ओम ओम ओम। आरम्भसमये एव कंटिन्यूअस तत्र विकल्पः। अस्तु। विकल्पः किञ्च प्राणहोमपर्यन्तम् अनिवार्यम्। प्राणहोमपर्यन्तम् अनिवार्यम्। अनिवार्यं, ततः परं पञ्चहोमपर्यन्तम् विकल्पः। धन्यवादः। अस्तु। यदि घृतं न भवति, दधि एव, दुग्धं वा? क्षीरमेव, ओम ओम। अन्यं जलमेव अपि नास्ति, तथा नास्ति। नास्ति। दधि क्षीरम् उपयोगं कर्तुं शक्नुमः। गोरसः। अस्तु, धन्यवादः महोदय। अन्य जनाः काचन सन्देहाः सन्ति चेत् पृच्छन्तु। संस्कृतमाध्यमे प्रयत्नं कुर्वन्तु। अद्य सम्प्रदायविषये। हरि ओम् महोदय। वैष्णवी महोदय। आं महोदय, नमस्कारः महोदय। नमस्कारः महोदय, काप्रे महोदय उक्तवान् किल तिष्ठन् भोजनं निषिद्धम् इति। अत्र इदानीन्तनकाले विवाहसन्दर्भे तिष्ठन् एव भोजनं प्रचलति खलु महोदय, कथं करणीयम्? कथं करणीयं किमपि नास्ति। अस्तु एतत् दोषस्य विषयः अस्ति। अस्तु महोदय। कथं करणीयं मा करोतु। बफे इति उक्तवान् खलु महोदय, बफे सिस्टम् इति, अतः एव। बफे इति तु सम्पूर्णरूपेण दुष्टमस्ति। अस्तु महोदय। दोषमस्ति। तत् पशूनाम् अस्ति, पशूनां, मनुष्याणां नास्ति। पशूनां बफे इति पशूनां। महिषभोजनं मा करोतु। आं महोदय, धन्यवादः। अस्तु। सूत्रमिति उक्तवन्तः, कथम् आचरणीय भवन्तः चिन्तनीयम्। आं महोदय। अस्तु, अनन्तरं कृपया एकमेकं कृत्वा आगच्छन्तु, सन्देहान् पृच्छन्तु। नमस्ते महोदय, अहं विश्वेश्वरराव अस्मि महोदय। मम सन्देहः एकः। तेलुगु वर्षस्य नामानि सन्ति किल, केचन वर्षस्य नामानि भयङ्कराणि सन्ति। क्रोधिनाम संवत्सर, कः कृतवान् एतस्य नाम? मम सन्देहः महोदय। एषः ज्योतिषशास्त्रस्य विषयः, ज्योतिषे प्रश्नः भवेत्। ज्योतिषशास्त्रस्य, अस्तु अस्तु महोदय। पञ्चाङ्गकक्षायां पृच्छतु महोदय। अस्तु अस्तु महोदय। सनातनधर्म कोर्स् माध्यमे पञ्चाङ्गकक्षा एका भविष्यति, तत् कक्षायां पृच्छतु। कृष्णकुमार महोदय। अनन्तरम् अत्र वड्लमानि प्रसादराव महोदय। नमस्कारः महोदय। विद्वद्वरः काप्रे वर्यः सम्यक् सूचितवान्।
यत् नूतनवत्सरे प्रतिदिनं वयं भगवद्गीतायाः द्वौ श्लोकौ स्वीकृत्य अभ्यासं कुर्मः। एतत् शिरोधार्यः, किन्तु तस्य अनुष्ठानविषये अहं आनन्दकुमारवर्यस्य साहाय्यं याचे, यतः सः इदानीन्तनकाले सप्ताहे एकवारं वा द्विवारं वा भगवद्गीता श्लोकविवरणं प्रेषयति। अतः काप्रेवर्यस्य सूचनानुसारेण आनन्दकुमारवर्यः नूतनवर्षे श्लोकद्वयं प्रतिदिनं विवरणपूर्वकं प्रेषयति चेत् अनुष्ठानं साध्यं भवति। धन्यवादः महोदय। अहं 20 संवत्सरपर्यन्तः प्रतिदिनं गीतापारायणं कृतवान्। प्रतिदिनं सार्धसप्तवादने गीतापारायण आरम्भः भवति। तत्र 5 वा 6 श्लोकाः पठित्वा तस्याः विवरणमपि ददामि। इदानीं विवाहिकचूडामणि चलति, विवक्षचूडामणि क्षम्यतां, शङ्करभाष्यं चलति, 18 चलति इदानीं। सो भवान् सर्वेभ्यः सर्वे जनानाम् आह्वानं करोमि। सार्धसप्तवादने भवान् आगच्छन्तु, 2 श्लोकं श्रुत्वा तदनन्तरं गच्छन्तु। आं महोदय, धन्यवादः। प्रतिदिनं चलति। श्वः पर्यन्तम् अद्य एकसप्ताहः अहं विरामं दत्तवान्। श्वःतः पुनः आरम्भं करोमि। भवन्तः आगच्छन्तु। कः समयः भवान् दातुं शक्नोति तत्पर्यन्तं स्थित्वा तदनन्तरं गच्छतु। 1 घण्टा चलति। आं महोदय, धन्यवादः। महोदय, तस्य लिङ्क् समूहे प्रेषयतु महोदय। लिङ्क् इदानीं प्रेषयामि, इदानीं स्थापयामि। अहं समूहे प्रेषयतु महोदय। गूगल् मीट् लिङ्क् अस्ति। मम संस्कृतभाषा पाठ्यस्य लिङ्क् अस्ति खलु, संस्कृतभाषा कक्षा लिङ्क् अस्ति खलु, तथैव संस्कृतकक्षा लिङ्क् अस्ति, गूगल् मीट् लिङ्क्, सेम् लिङ्क्। इदानीं पुनः प्रेषयामि अत्र। यदि लिङ्क् आवश्यकं चेत् मां सन्देशं प्रेषयतु। इदानीं चाट् मध्ये प्रेषयित्वा अहं नोट् करोमि। प्रेषितुं प्रयत्नं करोमि। यदि न कर् शक्नोमि चेत् भवन्तः मां सन्देशं प्रेषयतु। अस्तु, अहं प्रेषयामि। गीतापारायण एक ग्रूप् अस्ति, तत् ग्रूप् योजयामि। इतोपि वक्तुम् इच्छन्ति वा? नमस्कारः महोदय, अहं नारायण शास्त्री। नमस्कारः काप्रे महोदय। आनन्दकुमार महोदय, भवान् म्यूट् अस्ति। वदतु वदतु। नमस्ते नमस्ते। हरि ओम्। नमस्कारः महोदय। बीएन् शास्त्री महोदय वदतु। अरे काप्रे महोदय, नमस्कारः। पुनरेकवारं वदन्तु महोदय। वीडियो स्थापयितुं शक्यते चेत् सम्यक् भवति महोदय। बीएन् महोदय शक्यते चेत्, नो चेत् चिन्ता मा करोतु। अस्तु महोदय। महोदय काप्रे महोदय, पुनरेकवारं वदन्तु महोदय। जलपात्रं वामपार्श्वे निक्षिपति चेत् दोषः इति उक्तवन्तः भवन्तः।
ओम ओम ओम। तस्य विवरणं स्वल्प नाम दक्षिणभागे भवेदिति तात्पर्यम्। आम् ततश्च जलपात्रस्य ग्रहणमपि दक्षिणहस्तेनैव भवेत्, न तु वामहस्तेन। वयं औदीच्यानाम् आचारं पश्यामश्चेत् ते तथैव कुर्वन्ति। दक्षिणेनैव हस्तेन जलं पिबन्ति, दक्षिणेनैव हस्तेन जलं पिबन्ति, वेरी गुड सर। जलपात्रमपि दक्षिणभागे एव स्थापयन्ति। मम दाक्षिणात्यानां तथा पितामहः आचारः दृश्यते। वामपात्रे वामहस्तेन पानमिति तत् सर्वथा निषिद्धमेव, तस्य कुत्रापि समाधानं नास्ति। वदतु वदतु। मम पितामहः एवमेव गृहीतवान् इति मन्ये महोदय। सः जलपात्रं दक्षिणहस्ते स्वल्प उपरि निक्षिप्य सत्यं पिबति स्म। सत्यं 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 न वामहस्ते इति मम अभिप्रायः। सत्यं सत्यं तथैव शिष्टानाम् आचारः, तथैव प्राचीनानाम्। ओम मगर परन्तु कन्वीनियन्स् पश्यति चेत् वामहस्त इति कन्वीनियंट। I'm in the class. न पशुवत् आचरणं बहु I don't know कन्वीनियंट। anything. पशुवत् आचरणं सर्वथा अनुकूलं भवति। गानवत्, गर्दभवत्, No, they अश्ववत्, have to leave the space for वृषभवत् you. They are not doing anything. अत्यन्तम् Just अनुकूलमस्ति। moving the left. किञ्च वयं मनुष्याः खलु, वयं न श्वानाः न गर्दभाः इति कारणेन धर्मः अस्माकं प्रधानः। तत् दक्षिणहस्ते एव पानम् आवश्यकम्। ओम ओम दक्षिणहस्तेन एव धारणीयम्। दक्षिणहस्तं भोजनं करोमि खलु, तेन का चिन्ता, न दोषं नास्ति। कः दोषः, कः दोषः? पुनः पात्र यथा भोजनपात्रस्य क्षालनं तथा जलपात्रस्य क्षालनम्, तावदेव इति। तत्र महान् कुम्भस्तु न स्वीक्रियते खलु, एकं लघुपात्रमेव, यावद् आवश्यकं तावत् पात्रं स्वीकरोतु। यथा भोजनसमये अन्नं कियद्वा भवतु, पात्रे यावत् भुज्यते तावदेव स्वीकुर्मः खलु, तथा एव यावत् पातव्यं तावदेव स्वीकर्तव्यं। तदर्थमेव तस्य पानपात्रमिति पृथक् संज्ञा भवति। जलपात्रम् अन्यत्, पानपात्रं पृथक्। प्रत्येकस्य पानपात्रं स्वतन्त्रं भवेत्, यथा भोजनपात्रं तथा। महोदय तदैव करोति चेत् एङ्गिलिचेतो मुट्कुन्नारु इति उक्तवान् खलु महोदय। तेन को दोषः, तेन को दोषः? पुनः एकस्य पात्रस्य अन्यः उपयोगं न करोति खलु। आं महोदय। सत्यं, तावदेव। धन्यवादः। पुनः पात्रक्षालनं कर्तव्यमेव। मम पितामहः एवमेव गृहीतवान् इति उक्तवान् किल। सः वामपात्रे जलपात्रं स्वीकृत्य दक्षिणहस्ते उपरि निक्षिप्य హ్యాండ్ ఇలా రేస్ చేసి తినేవారు, అలా తాగేవారు అని నేను అనుకుంటున్నాను. కేవలం భవతాం పితామహः इति न, इदानीमपि शिष्टाः तथैव कुर्वन्ति। इदानीमपि शिष्टाः ज्येष्ठाः तथैव कुर्वन्ति, वयं न पश्यामः तावदेव। ధన్యవాదం. अन्यविषये धन्यवादः। अन्य कोऽपि महानुभावाः आगच्छन्तु कृपया। श्रीराम महोदय अस्ति खलु, डॉक्टर श्रीराम महोदय सन्देशं प्रेषितवान्, वक्तुम् इच्छन्ति वा श्रीराम महोदय? दर्भा श्रीराम महोदय। हरि ओम्। अस्तु, कोऽपि सन्देहः न सन्ति चेत् अहं संस्कृतभारत्याः के सम्भाषण कक्षायां केचन पाठ्यविषयाः सन्ति, तानि विषये किञ्चित् वक्तुम् इच्छामि। प्रथमदिने के विषयानि पाठयन्ति तत् विषये किञ्चित् परिचयं करोमि इति गुरुवर्यस्य अनुज्ञया।
गुरुवर्य वदामि वा? मम सन्देहम् एकं पृच्छामि अस्ति वा? अस्तु अस्तु। सन्देहः अस्ति तो काप्रे महोदय उक्तवान् किल महोदय, त्रिषु कार्येषु मौनम् आवश्यकम् इति। स्नानं भोजनं तदेव वयं कुर्मः महोदय। अनुष्ठानम् इति अहं न जानामि। का महोदय अनुष्ठानम् इति अर्थः? अनुष्ठानमिति सामान्यपदम्। आचरणं सन्ध्यावन्दनप्रभृत्य अश्वमेधपर्यन्तम् यत्किं वा भवतु। लक्ष्मी अर्चनं करोति खलु, गौरीपूजनं, आं महोदय। तदनुष्ठानमेव। ललितापारायणं तदपि अनुष्ठानं। समये मौनं तिष्ठति। आम् एवं एवं। धन्यवादः। अस्तु अस्तु। संस्कृतभारती पाठ्यविषये किञ्चित् वदामि महोदय, भवतः अनुग्रहः। वदतु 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 वदतु। प्रथमपाठः अस्ति पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। प्रथमपाठः आरम्भं कुर्मः। भवतः नाम किम्? यदि if I want to ask your name, మీ యొక్క పేరుని అడగాలి అంటే మీరు మగవాళ్ళు అయితే, if you are a male person, if I want to ask you your name, అహం తథైవ పృచ్ఛామి. అహం తథైవ పృచ్ఛామి. భవతः నామ किम्? భవతः నామ किम्? यदि भवा महिला अस्ति चेत् भवत्याः नाम किम्? भवतः नाम किम्? भवत्याः नाम किम्? पुरुषस्य प्रश्नः अस्ति भवतः नाम किम्? महिला कृते भवत्याः नाम किम्? नाम किम्? समाधानं किं भवति? पुरुषः वदति अहं पुरुषः, अहं रामः, अहं प्रभाकरः, तथैव समाधानं भविष्यति। यदि महिला अस्ति चेत् अहं महिला, अहम् अध्यापिका, अहं सीता, अहं राधा, अहं लता, अहं गायत्री, तथैव भवति। तो प्रश्न समाधानं। भवतः नाम किम्? अहं प्रभाकरः। भवत्याः नाम किम्? अहं सीता, अहं लक्ष्मीः, तथैव समाधानं भवति। प्रश्न समाधानं भवति। तदनन्तरं यदि वयं दूरस्थलस्य पुरुषः वक्तुं चेत् सः प्रयोगं कुर्मः। सः वस्तु वा या पुरुषः वा, पुरुषशब्दस्य प्रयोगं कुर्मः चेत् सः। दीपः पुरुषशब्दमस्ति। दीपः, वृक्षः पुरुषशब्दः अस्ति। तो सः वृक्षः, सः दूरदेशे भविष्यति। सः यदि वृक्षः समीपमस्ति, यदि समीप समीप पुरुषशब्दस्य प्रयोगं कुर्मः चेत् एषः आसन्दः, आसन्दः पुरुषशब्दः, एषः आसन्दः, सः वृक्षः, सः वृक्षः, एषः आसन्दः, सः वृक्षः, सः रामः, सः बालः, सः पुरुषः, सः अध्यापकः, सः आचार्यः, सः गुरुः, सः हरिः, तथैव। समीपमस्ति चेत् एषः, अयमपि प्रयोगं कुर्मः। अयम् आसन्दः, अयं पुरुषः, नियर बाय मेल पर्सन, अयं पुरुषः, एषः पुरुषः, तथैव। यदि महिला कृते वदामः चेत् सा महिला दूरप्रदेशे अस्ति, सा महिला, एषा महिला समीपे अस्ति, सा लता, एषा लेखनी, लेखनी स्त्रीलिङ्ग शब्दमस्ति, एषा लेखनी, सा महिला, एषा लेखनी,
यदि नपुंसकशब्दमस्ति चेत् कुड्यं दूरप्रदेशे अस्ति कुड्यं कुड्यं नपुंसकशब्दमस्ति तत् कुड्यं तत् दूरप्रदेशे अस्ति तत् कुड्यं यदि समीपे अस्ति चेत् एतत् एतत् पुस्तकम् यदि अयं शब्दस्य प्रयोगं कुर्यात् इयं लेखनी एषा लेखनी इयं लेखनी एतत् पुस्तकम् इदं पुस्तकम् एकमेव इदं पुस्तकम् एतत् पुस्तकम् एकमेव तत् कुड्यं दूरप्रदेशे वस्तु चेत् दूरप्रदेशे महिला अस्ति चेत् सा महिला तो पुनः एकवारं वदामि सः पुरुषः सः वृक्षः एषः आसन्दः सा महिला एषा लेखनी सा महिला इयं लेखनी सः वृक्षः अयम् आसन्दः एषः आसन्दः सा महिला एषा लेखनी इयं लेखनी तत् कुड्यम् एतत् पुस्तकम् इदं पुस्तकम् तथैव नेक्स्ट सः कः प्रश्नवाचकं कः का किं यदि पुल्लिंग प्रश्नः अस्ति चेत् कः सः कः हु इज दैट मेल पर्सन सः वृक्षः सः दीपः सः रामः सः बालः समाधान सा का फॉर फीमेल सा का अर्थात सा महिला समाधान सा लता समाधान एषा का एषा लेखनी एषा का एषा लेखनी एषः कः एषः आसन्दः एषः आसन्दः तत् किं तत् कुड्यम् एतत् किम् एतत् पुस्तकम् तथैव नेक्स्ट तदनन्तरं अस्ति अहं प्रभाकरः अहं प्रभाकरः भवान् कः अहं प्रभाकरः भवान् कः समाधानं भवति अहं रामः अहं बालः अहम् आनन्दः तथैव अहं प्रभाकरः भवान् कः अहं प्रभाकरः भवती का अहं प्रभाकरः भवती का अहं प्रभाकरः भवती का अहं प्रभाकरः भवती आंसर् भवति अहं महिला अहं लता अहं गायत्री अहं सीता तथैव नेक्स्ट क्वेश्चन विल बी भवान् महिला वा भवान् छात्रः वा प्रश्न भवान् छात्रः किं भवान् महिला वा समाधानं भवान् महिला भवान् पुरुषः महिला स्त्रियः समाधानं किं भवति न भवति खलु न अहं महिला न अहं पुरुषः भवती महिला वा भवती महिला एव खलु स्त्री तो भवती महिला वा आम् अहं महिला भवान् महिला वा न अहं महिला न अहं पुरुषः एतत् लेखनी वा एषा लेखनी वा और एतत् लेखनी वा न एतत् लेखनी न एतत् पुस्तकम् अस्ति तथैव प्रयोगं कुर्मः अस्ति नास्ति पुस्तकम् अस्ति पुस्तकं नास्ति पुस्तकं नास्ति पुस्तकम् अस्ति पुस्तकं नास्ति अस्ति नास्ति प्रयोगं यदि पुस्तकम् अस्ति पुस्तकं नास्ति हस्ते पुस्तकम् अस्ति हस्ते पुस्तकं नास्ति नेक्स्ट
अत्र तत्र प्रयोगम्, अत्र तत्र कुत्र प्रयोगम्, अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र प्रयोगम्। अत्र प्रयोगं चेत् अत्र दूरप्रदेशे अस्ति चेत् किमपि वस्तु पुरुषः महिला दूरप्रदेशे अस्ति चेत् तत्र तत्र दूरप्रदेशं तत्र, समीपप्रदेशम् अत्र, अत्र अत्र पुस्तकमस्ति तत्र कुज्यमस्ति, अत्र पुस्तकमस्ति तत्र कुज्यमस्ति, कुज्यं कुत्र अस्ति तत्र अस्ति, पुस्तकं कुत्र अस्ति अत्र अस्ति, अत्र तत्र कुत्र, अन्यत्र अन्यत्र मम वाहनम् अन्यत्र अस्ति, वाहनम् अन्यत्र अस्ति, वाहनं कुत्र अस्ति, वाहनम् अन्यत्र अस्ति, सर्वत्र सर्वत्र देवः अस्ति, सर्वत्र देवः अस्ति, सर्वत्र देवः, सर्वत्र वायुः अस्ति, सर्वत्र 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 वायुः अस्ति, सर्वत्र देवः अस्ति, एकत्र पुस्तकम् अस्ति, पुस्तकम् अस्ति, पुस्तकम् अस्ति, एकत्र पुस्तकानि सन्ति, अत्र पुस्तकम् अस्ति, अत्र पुनः पुस्तकम् अस्ति, अतः इतोपि पुस्तकम् अस्ति, पुस्तकानि सन्ति, एकत्र पुस्तकानि सन्ति, एकत्र पुस्तकानि सन्ति, अत्र महिला अस्ति, अत्र महिला अस्ति, द्वितीय महिला अस्ति, अत्र तृतीय महिला अस्ति, अत्र महिलाः सन्ति, महिलाः एकत्र सन्ति, महिलाः एकत्र सन्ति, अत्र पुरुषः अस्ति, अत्र पुरुषः अस्ति, अत्र पुरुषः अस्ति, पुरुषाः एकत्र सन्ति, अत्र आसन्दः अस्ति, अत्र आसन्दः अस्ति, अत्र आसन्दः अस्ति, अत्र आसन्दाः सन्ति, एकत्र सन्ति, अत्र आसन्दाः एकत्र सन्ति, एकत्र अर्थात् वन प्लेस, एट वन प्लेस, अत्र एकत्र, अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र। रामः, नौ नेक्स्ट पेज, रिलेशन। रामः कस्य पुत्रः? रामः कस्य पुत्रः? रामः दशरथस्य पुत्रः, रामः दशरथस्य पुत्रः, सः रामः, रामस्य पुत्रस्य तस्य नाम किं? सः रामः, तस्य नाम किं? सः रामः, तस्य नाम किं? सः रामः, तस्य नाम रामः, सः रामः तत्र तिष्ठति, तस्य नाम किं? तस्य नाम रामः, तत्र वृक्षः अस्ति, तस्य नाम किं? तस्य नाम आम्रवृक्षः, तस्य नाम आम्रवृक्षः। तथैव तस्य कस्य प्रयोगं, कस्य प्रश्नः अस्ति तस्य समाधानं भवति। यदि स्त्रीलिङ्गशब्दमस्य तस्याः, तस्याः नाम किं? तस्याः नाम सीता, तस्याः नाम सीता, तत्र लता अस्ति, क्रीपर् लता अस्ति, तस्याः नाम किं? तस्याः नाम लता। तथैव कस्याः नाम लता? तस्याः नाम लता, कस्य नाम रामः? तस्य नाम रामः, कस्य प्रश्न अस्तु। मम पुत्रः, मै सन्, मम प्रयोगं, मम पुत्रिका, मम लेखनी, मम शिरः, मम केशः, मम हस्तः, मम कण्ठः, मम वदनं, तथैव मम प्रयोगं। भवतः पुस्तकं कुत्र अस्ति? दट् इस् युवर् बुक्। भवतः पुस्तकं कुत्र अस्ति? भवत्याः पुस्तकं कुत्र अस्ति? फॉर लेडीज, आस्किंग फॉर लेडीज। भवत्याः पुस्तकं कुत्र अस्ति? भवतः पुस्तकं कुत्र अस्ति? तथैव बालकस्य नाम किम्? एषः बालकस्य नाम किम्? एषः बालकस्य नाम रामः। एषः बालिकायाः नाम किम्? एषा बालिकायाः नाम सीता। अस्तु, एतत् पुस्तकस्य नाम किम्? पुस्तकस्य नाम गीता, श्रीमद्भगवद्गीता।
पुस्तकस्य नाम भगवद्गीता भगवद्गीता पुस्तकमस्ति। अस्तु, तथैव वयं सम्भाषणं कर्तुं शक्नुमः इति प्रथमदिनस्य पाठ्यविषयानि सन्ति। ऐ होप् सर्वेभ्यः अवगतमस्ति इति चिन्तयामि। तथैव किञ्चित् किञ्चित् प्रयोगं कुर्वन्ति चेत् अभ्यासं भविष्यति इति मत्वा अहम् आरम्भं करोमि। इति क्रोधिनामसंवत्सरे इतोपि वयं सङ्कल्पं स्वीकुर्मः। तथैव सम्भाषणविषये अपि 10-15 निमिषानि विषय वयं सम्भाषणं कृत्वा अभ्यासं कुर्मः इति चिन्तयामि। सर्वेभ्यः आगच्छन्तु, मम साकं संस्कृतभाषायां पाठनं श्रवणं कुर्वन्तु। क्रोधिनामसंवत्सरे कुर्मः इति वयं सङ्कल्पं स्वीकुर्मः इति अहं वदामि। नमस्कारः, धन्यवादः। आनन्दमहोदय। आम्, धन्यवादः महोदय। एतत्तु अत्यन्त उपयोगकरविषयमस्ति। एषः पाठः अत्यन्त उपयोगकरपाठः अस्ति। अत्र जनाः किञ्चित् एकं वारं वा वारद्वयं वा कृपया वीडियो रेकार्डिङ्ग् श्रुत्वा किञ्चित् अभ्यासं कुर्वन्ति चेत् आगामि रविवासरे सम्यक् रूपेण एतानि वाक्यानि उपयोगं कृत्वा सम्भाषणं कर्तुं शक्नुवन्ति इति अहं मन्ये। अस्तु, अन्य कोऽपि अस्ति चेत् वदन्तु, नो चेत् समापनं कुर्मः। कप्पगन्तुल कृष्णकुमार महोदय अद्य तु न उक्तवान्। किमपि विषयं स्वीकृत्य नमस्कारः। किञ्चित् अभ्यासमेव। महोदय वदन्तु वदन्तु महोदय। मम नाम कृष्णकुमारः। नाम नपुंसकशब्दमस्ति। मम नाम कृष्णकुमारः। अहं निवृत्त वित्तकोषाधिकारी। मम एकं पुत्रः एकं पुत्रिकायाः। एकः पुत्रः अस्ति। एकः पुत्रः अस्ति। एका पुत्रिका एका पुत्रिका अस्ति। सिंपल वाक्य, डोंट मिक्स अप टू थिंग्स। मम पुत्रः मम पुत्रः कार्यालये कार्यं करोति। मम पुत्रः कार्यालये कार्यं करोति। मम पुत्रः कार्यालये कार्यं करोति। मम पुत्रिका अमेरिका देशे पठति। मम पुत्रिका अमेरिका प्रदेशे पठति। अहं प्रवेशार्थ पञ्जीकरण कृतवान् अस्ति। अहं प्रवेशपरीक्षा कृते पञ्जीकरणं कृतवान्। महोदय मा लिखतु, इदानीं मा लिखतु, अवगाहनं कुर्वन्तु, अभ्यासं कुर्वन्तु। इदानीमेव मा लिखतु, समयं व्यर्थं मा भवतु। अहं प्रवेशार्थ परीक्षा पञ्जीकरणं कृतवान् अस्ति। कृतवान् सम्यक् एव अस्ति, न आवश्यकं, कृतवान्। कृष्णकुमार महोदय एवं उत्तममस्ति। अन्य कोऽपि? कृष्णकुमार महोदय किमपि विषयं स्वीकरोतु, सब्जेक्ट् किमपि विषयं स्वीकरोतु, किञ्चित् लेखनार्थं प्रयत्नं कुर्वन्तु। उगादि विषये
तेलुगुमाध्यमे लेखितुं शक्नोति खलु? अत्र चिन्तयन्तु संस्कृतमाध्यमे कथं लेखितुं शक्नोमि इति। इदानीं प्रवेशः खलु किञ्चित् तथैव लघु लघु वाक्यानि लेखितुं शक्यन्ते महोदय। सम्यक् इदानीं प्रयत्नं सम्यक् वा? अत्र 10 दिनसम्भाषणानन्तरम् एव जनाः सम्यक् रूपेण वदन्ति लिखन्ति च। अतः प्रवेशानन्तरं तु अवश्यं लेखितुं शक्नुवन्ति। अस्तु अस्तु महोदय। वैष्णवी महोदय, इदानीम् अहं प्रयत्नं करोमि महोदय। उगादि क्रोधी नाम संवत्सरस्य कृते किञ्चित् सम्भाषणं कर्तुम् अहं प्रयत्नं करोमि महोदय। उत्तमम्। आगामि रविवासरे आगामि इदानीं मास्तु वा महोदय? आगामि रविवासरे वदामि वा? इदानीं वक्तुं शक्यते चेत् वदन्तु। अहं प्रयत्नं करोमि, स्वचिन्तया अहं प्रयत्नं करोमि महोदय। वीडियो नास्ति? उत्तमम्, आरम्भं करोतु। वीडियो नास्ति वा वैष्णवी? नास्ति महोदय, कृपया महोदय वदन्तु। महोदय, उगादि पर्वदिन श्वः क्रोधी नाम संवत्सर एव आगच्छति। तत् नूतन संवत्सरः, शुभकृत् शोभकृत्, तदनन्तरं क्रोधी संवत्सरः। तदनन्तरं महोदय क्रोधी इति उग्ररूपम् एव अर्थः भविष्यति। तदैव सर्वे जनाः शान्तिरूपेण भवितुं प्रयत्नं कुर्मः। तदनन्तरं महोदय उगादि पर्वदिने एव नूतनवस्त्राणि धारयित्वा सर्वे जनाः मन्दिरं गत्वा पूजां कृत्वा सर्वे ज्येष्ठाः नमस्कारं कृत्वा कानिचन मञ्चिकार्य उत्तमकार्याणि कृत्वा भगवद्गीता पठनं कृत्वा एव तद्दिनं का प्रारम्भं भविष्यति तदैव संवत्सरं क्रोधी नाम संवत्सर पर्यन्तम् अपि सम्यक् भवति इति अहं मन्ये महोदय। अतः एव तद्दिने शुभकार्यं खचित निश्चयेन कर्तव्यम् इति मम आलोचना महोदय। उत्तममस्ति। कृत्वा कृत्वा त्यक्त्वा भवती तत्र स्थापयतु, अन्यं वाक्यं सपरेट् करोतु। अस्तु कृत्वा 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 5 कृत्वा कृतवती मा करोतु, तथैव मा करोतु। आम् महोदय। एकं विषयं ఒక క్రియ ఒకసారి, एकवाक्यं వన్ యాక్షన్ ఒక వాక్యం, तथैव ब्रेकअप करोतु। आम् महोदय। तथैव सम्यक् भवति, सम्यक् अवगाहना भविष्यति। आम् महोदय, धन्यवादः। उत्तमप्रयोगः, धन्यवादः। उगादि पर्वदिने अहं कानिचन बालकान् स्वीकृत्य संस्कृतं परिचयं स्वीकरोमि। कानिचन बालकान् स्वीकरोमि। काञ्चन बालकान् स्वीकरोमि। तदनन्तरं बालकानां मम गृहम् आह्वयामि। बालकान् उपविश्य अहं मधुरं वा नो चेत् उगादि पच्चडि उगादि लेह्यं वा अहं ददामि। तदनन्तरम् अहं कानिचन बालकानां कृते एकं पुस्तकम् अपि, पेन्सिल् वा लेखनी वा फलकं वा कोऽपि मम शक्त्यानुसारम् अहं ददामि महोदय। उत्तमकार्यमस्ति। धन्यवादः महोदय। एतत् मम स्वचिन्तः वाक्यानि अशुद्धः अस्ति कृपया क्षम्यतां महोदय। मम स्वचिन्तनम् अस्ति। मम स्वचिन्तनम् अस्ति महोदय। धन्यवादः, नमस्कारः। उत्तमम् उक्तवती, तथैव करोतु। धन्यवादः महोदय। शुभं भूयात्। धन्यवादः। अन्यजन कोऽपि वक्तुम् इच्छन्ति वा? कर्ता कर्म क्रिया तथैव రెండు కర్తలు తీసుకో, రెండు కర్మలు తీసుకోవద్దు, ఒకే కర్మే, ఒక క్రియ ఒక కర్మ, 2 కర్మలు 2 క్రియలు అలా తీసుకుంటే పెద్దదైపోతుంది సెంటెన్స్. అంటే మహోదయ ఒకే వాక్యంగా చెప్పాలంటే ఇది చేసి అది చేశాను, ఇది చేసి అది చేశాను. వాక్యం చెప్పడం అనేది కొంచెం హైయర్ లెవెల్ ప్రయోగం. అస్తు మహోదయ, అది హైయర్ లెవెల్ ప్రయోగం. ధన్యవాదాలు మహోదయ. सम्यक् एव, दोषः नास्ति। धन्यवादः महोदय, नमस्कारः।
इतोपि कोऽपि वक्तुमिच्छन्ति वा? समापनं कुर्मः। आनन्दकुमार महोदय। आं महोदय। अस्तु। अस्तु, सर्वेभ्यो पुनः धन्यवादान् समर्प्य समापनं कुर्मः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पौत्रिणः। अधनाः सधनाः सन्तु जीवन्तु शरदां शतम्। सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते। पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। अस्तु, धन्यवादः। अहम् इदानीं प्रार्थयामि। डॉक्टर बाबू महोदय कृपया आगच्छन्तु। जनगणमन इति गायन्तु कृपया। अस्तु अस्तु महोदय, धन्यवादः। जनगणमन अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंधु गुजरात मराठा द्राविड उत्कल वंगा। विंध्य हिमाचल यमुना गंगा उच्छल जलधि तरंगा। तव शुभ नामे त्यागे तव शुभ आशीष मागे। गाहे तव जय गाथा जनगण मंगलदायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे। जय हिंद। जय हिंद। जय हिंद। जय हिंद। जय श्री राम। जय श्री राम। जय श्रीराम। स्वस्ति। सर्वेभ्यः विनति अस्ति।